नवग्रहस्तोत्रम् आदित्याय च सोमाय मङ्गलाय च बुधा गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः सूर्यस्तोत्रं जपकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाग्नं प्रणतोऽस्मि दिवाकरम् चन्द्रस्तोत्रं दधिशङ्खकुशारादं क्षीणोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं कुजस्तोत्रं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च तं मङ्गलं प्रणमाम्यहं बुधस्तोत्रम् प्रियङ्गुलिकाश्यामं रूपेणां प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम् शुक्रस्तोत्रं हिमकुन्दमुनालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं तं भार्गवं प्रणमाम्यहं शनिस्तोत्रं नीलाञ्जनसभाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनिश्चरं राहुस्तोत्रम् अर्धकायमहावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं केतुस्तोत्रम्